पुरुषसूक्त। हरि ओम सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् स भूमिं विश्वतो रुत्वा अट्टतिष्ठदशाङ्गुलम्। पुरुष एवेदं सर्वं यत् भूतं यच्च भव्यम् उतामृतस्य सानो यजन्येनातिरोहति। एतावानस्य महिमात्मजायश्च पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि। त्रिपादूर्ध्वम् उदेत् पुरुषः पादस्याभवत् पुनः ततो विश्ववेत् कामत् शासनानशने अभि। तस्मादिराळ जायेत विराजोऽधि पुरुषः स जातो अत्यरिष्टत् पश्चात् भूमतः पुरः। यत्पुरुषेण हविषा देवा यज्ञवतन्वत वसन्तस्य जिदाश्चं ग्रीष्म इद्म शरद्दविः तं यज्ञं वैशि पोक्षन् पुरुषं जातमग्रतः तेन देवा अर्जन्त साध्या ऋषयश्चये। तस्मात् अग्नात् सर्वभूतः सम्प्लुतं पुष्णाजं पश्चिमचक्रे वायव्या नारण्यां ग्राम्याश्चये। तस्मात् अग्नात् सर्वभूतः रुचः सामानि जग्निरे छन्दांसि जग्निरे तस्मात् धजुष्माद् जायत। तस्मात् अश्वा अजायन्ते एके चोभयादतः घावोः चक्रे तस्मा जाता अजावयः। यत्पुरुषं यदधु कतिदा कल्पयन् मुखं किमस्य को बाहु काहुरुपादा उच्यते। ब्राह्मण अस्य मुखमासिता बाहुराजन्यकृतः उरुतदस्य उद्देश्यः पद्मापां शूद्र अजायत। चंद्रमा मनसो टातक चक्षुः सूर्य अजायत। मुखादिन्द्रश्चाग्निश्च प्राणादार्यो जायत। नाभ्या आसीदन्तरिक्षं शिष्णोर्ध्वो समवर्तत पद्माभ्यां भूमिर्दिशः सोत तथा लोकाम कल्पयन्। सप्ताशासनपदः स्त्रीः सप्तसमितः कृताः देवा यज्ञं तन्मानः बन्धनं पुरुषं पशुं। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त्र यत्र पूर्वे साध्याः सन्ति देवाः। हरि ओम अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः। इदं विष्णुर्विचक्रमे त्रिधानि ददे पदं समूढमंस पांसुरे त्रिपदा विचक्रमे विष्णुगोपादाभ्यः। अतो धर्माणि धारयन् विष्णोः कर्माणि पश्यत्यतो वृतानि पस्पसे इन्द्रस्य युज्यः सुखा। तद् विष्णोः परमं पदं सदा पश्यन्ति सूर्यः दिव्यचक्षुरा ततं। तद् विप्रासो विपन्यो जागृवांस संविदते विष्णोरित परमं पदम्। शान्ति मंत्र। ओम देवस्य सवितुः पश्चिन्नो भावभ्यां पुष्णो हस्ताभ्यां अग्ने तेजसा सूर्यस्य वर्चस्सेन्द्रियस्य दृढाभिचाभि बलायसे सैन्यदाय। ओम भूर्भुवस्समृताभिषेकोऽस्तु शान्तिः पुष्टितुष्टिचास्तु। ओम शान्तिः शान्तिः शान्तिः।